नमो नमः। तिष्ठन्तु सर्वे, तिष्ठन्तु। अस्तु, ह्यः वयं सर्वेषां श्लोकस्य अर्थम् अपि ज्ञातवन्तः। एकं श्लोकं वयं पठितवन्तः, बहु सुन्दरं श्लोकं वयं पठितवन्तः। श्लोकम् आसीत् आलस्यं हि मनुष्याणां शरीरस्थो महानिपुः। अद्य सप्तदिवसस्य कक्षायां भवन्तः हार्दिकम् अभिनन्दनम्। अद्य ये कक्षा अस्ति अस्माकं भारतदेशस्य विषये वयं ज्ञास्यामः। भारतदेशस्य विषये किं ज्ञास्यामः? सर्वप्रथम वयं सर्वे भारतदेशस्य दिशि अपि ज्ञास्यामः। दिशि किम् अस्ति जानन्ति कोऽपि न जानन्ति? भारते एकं सूक्ति अपि प्रसिद्धम् अस्ति। सूक्ति अस्ति, वयमपि अष्टकक्षायां पठितवन्तः। ये बालकाः अष्टकक्षायाः अत्र सन्ति ते बालकाः ते सूक्ति पठितवन्तः। सूक्ति अस्ति, गायन्ति ते देवा किल गीतकानि धन्यास्तु ते भारत भूमि भागे। किं सूक्ति अस्ति? श्लोक अपि भवान् कथितुं शक्नुमः, श्लोक अपि कह सकते हैं। तो सूक्ति अस्ति, गायन्ति ते देवा किल गीतकानि धन्यास्तु ते भारत भूमि भागे। यदा वयम् एतत् सूक्त्या तात्पर्यं पश्यामः, तात्पर्यम् अस्ति, ये मानवा भारत भूमिं जन्मं प्राप्नुवन्तः ते धन्यभागिनः सन्ति। किमर्थं? देवता अपि स्वयं, देवाः अपि स्वयं एतत् भूमिं गुणगानं कुर्वन्ति। अतः वयं सर्वे भाग्यशालिनः सन्ति। अद्य भारतदेशस्य विषये वयं सर्वे ज्ञास्यामः। एषः अस्माकं प्रिय भारतदेशः अस्ति। किमस्ति एषः? भारतदेशः अस्माकं प्रिय भारतदेशः अस्ति। भारतदेशे विभिन्नानि पर्वतानि सन्ति, विभिन्नानि नद्याः अपि सन्ति, विभिन्नानि राज्यानि अपि सन्ति। कति राज्यानि सन्ति भारतदेशे? कति राज्यानि सन्ति? 28 राज्यानि सन्ति। कति राज्यानि सन्ति? 28 राज्यानि सन्ति। अस्तु, अस्माकं किं प्रश्नः? बहु उत्तमं प्रश्नः। तिष्ठन्तु, बहु उत्तमं प्रश्नः पृच्छति। भवतः नाम किं? भवतः नाम? आयुष पृच्छति, भारतस्य राजधानी किं? भारतस्य राजधानी नवदेहली अस्ति। किम् अस्ति? नवदेहली अस्ति। इतोपि कोऽपि प्रश्नः अस्ति? बहु सुन्दरं प्रश्नः अस्ति। तिष्ठन्तु, दिल्ली कस्यां दिशि अस्ति? एतत् प्रश्नस्य उत्तरं पूर्वं वयं दिशि ज्ञास्यामः। अस्माकं देशे 4 दिशाः सन्ति। प्रथमः उत्तरं दिशा, दक्षिणं दिशा, अत्र पश्चिम दिशा, अत्र पूर्व दिशा। अस्तु, किं प्रश्नम् अस्ति? दिल्ली कस्यां दिशि अस्ति? दिल्ली अत्र अस्ति। तर्हि अत्र कस्यां दिशि अस्ति? कौन सी दिशा है? उत्तर दिशा। दिल्ली उत्तर दिशि अस्ति। इतोपि कोऽपि प्रश्नः? बहु उत्तमं। मानचित्रे राजस्थानं कुत्र अस्ति? कोऽपि उत्तरं दास्यति वा? कोई उत्तर देगा इसका? उत्तर प्रदेशे अस्माकं देशे राजस्थानम् अत्र अस्ति। अत्र काश्यां दिशा अस्ति? पश्चिम दिशा अस्ति। सम्यक्, तिष्ठतु। कोऽपि? हिमालय कुत्र अस्ति? हिमालय तो उत्तर दिशि अस्ति। हिमालय अत्र अस्ति न? अत्र। हिमालय उत्तर दिशि अस्ति। महाराष्ट्र कुत्र अस्ति? महाराष्ट्र अत्र अस्ति। महाराष्ट्र अत्र अस्ति। अत्र काश्यां दिशा अस्ति? अत्र पश्चिम दिशा अस्ति। अस्माकं राज्यं किम् अस्ति? कोऽपि उत्तरं दास्यति वा? अस्माकं राज्यम् उत्तर प्रदेशः अस्ति। अस्माकं राज्यं किम् अस्ति? अस्माकं राज्यम् उत्तर प्रदेशः अस्ति। गंगा का अस्ति? गंगा एक पवित्र नदी अस्ति। गंगा किम् अस्ति? पवित्र नदी अस्ति। यथा हिमालय अपि पवित्र पर्वतः अस्ति, यथा हिमालय अपि पवित्र पर्वतः अस्ति, तथैव गंगा अपि पवित्र नदी अस्ति। इतोपि
बिहार राज्य कुत्र अस्ति? बिहार राज्य तो अत्र अस्ति, अत्र का शम दिशा अस्ति, अत्र पूर्वम, उत्तरम अत्र अस्ति, अत्र पूर्वम दिशा अस्ति। उत्तर प्रदेशस्य राजधानी लखनऊ अस्ति। पश्चिम दिशि किं भवति? पश्चिम दिशि सूर्यास्तं भवति। अस्तु, पश्चिम दिशि सूर्यास्तं भवति, तर्हि सूर्योदय काश्यां दिशां भवति। यथा अधुना किं नामम् अस्ति? अरमान। अरमान वदति पश्चिम दिशा किं भवति? पश्चिम दिशा में क्या होता है? पश्चिम दिशे सूर्यास्त भवति, तर्हि सूर्योदय काश्यां दिशि भवति। राजस्थानस्य राजधानी जयपुर अस्ति। मम प्रश्नस्य उत्तरं कोऽपि न दास्यति वा? मम प्रश्नः कः अस्ति? यथा सूर्यास्तः पश्चिम दिशा भवति, तर्हि सूर्योदय काश्यां दिशां भवति, पूर्व दिशायां। किं नाम अस्ति भवतः? काव्या कर्तल ध्वनि वादनेन अभिनन्दनं कुर्मः वयम्। बहु सम्यक्। अस्तु। महाराष्ट्र कुत्र अस्ति? महाराष्ट्र अत्र अस्ति, अहम् उक्तवान् न? हा, तिष्ठतु। अस्तु, धन्यवादः। अद्य वयम्